दत्तात्रेयभक्तिनिरूपणस्तोत्रं श्रीगणेशाय नमः प्रयतेः सुलभो भक्त्यायमात्मा पुरुषः परः इति वेदादिनोक्तं तद्भक्तिर्मुख्यादुनोच्यते निर्विकल्पं परं ब्रह्म साक्षात्कर्तुमनीश्वराः ये मन्दास्तेऽनुकम्प्यन्ते स विशेषनिरूपणैः वशीकृते मनस्येषां सगुणब्रह्मशीलनात् तदेवाविर्भवेत् साक्षादभेदोपाधिकल्पनम् इत्युक्तेर्नवधा भक्तिर्व्याख्यात्र स्मरणात्मिका श्रेष्ठार्थ्यान्यत्र च व्याप्ता हृत्यश्च पदप्रदा सस्राङ्गात्मकर्माख्य भगवत्स्मरणात् सदा कृतं कर्माप्यकर्मैव येनैषद्राग्वीमुच्यते कृत्वेश्वरे परां भक्तिं भगवत्कीर्तनादपि तद्भक्तो मायिकम् पाशम् छित्त्वा याति सद्गतिम् तद्गुणश्रवणाच्चापि श्रद्धावानबहिर्मुखः समाहितो न सूयुर्न क्षिप्रं नैष्कर्म्यसिद्धिभाक् वज्राङ्कुशध्वजाब्जाङ्क भगवत्पादसेवनात् वित्त्वा मायावृतिं सत्त्वशुद्धो याति परम्पदम् शिष्टाश्रम् कनिष्ठिक्य लिखित्वा तारमन्तरे पत्रेष्विष्टाक्षरं चैकम् हृत्समावाह्य तत्र षट् प्रदर्श्यमुद्रारुष्यादीन् स्मृत्वा विन्यश्य चोङ्कृतेः मात्रा मात्राशाखाङ्गेषु हूकवाताग्यब्जीचतो मृता दत्वोपचारान् गन्धादीन् च पित्वाष्टसहस्रकम् तर्पयित्वा चाष्टशतमृश्यादीनेकवारतः पुनः सम्पूज्य विन्यस्य तं स्वात्मनिद्वसेत्परम् त्रिसन्ध्यमर्चनं त्वेवं यतेरन्यस्य चोच्यते लब्ध्वा पूर्वं स्वगृह्योक्तं द्विषत्वं भक्तिमान् शुचिः ज्ञात्वा प्राक्पुरश्चर्यां यथाविधि कृत्वा नेनार्चयेदर्चां नियतो नित्यकर्मकृत् लौहीं वा संस्कृतां शैलीं विभोः सास्रां सलक्षणां सोऽपि लब्ध्वाखिलान् कामान् देहान्ते तन्मयो भवेत् पुरा नारायणं ब्रह्मा सत्यक्षेत्रे दयानिधिं प्रणतपृच्छदेकं किमुपाश्यं दैवतं परम् स प्राहमामकं धाम यत्तत्रात्रे संस्थितं सदानन्दात्मकं शुद्धम् सात्विकं तारकं परम् विश्वरूपं जगद्योनिं तदेकोपाश्वदैवतं लकारं वह्निसंयुक्तं स तुण्डाक्षरबिन्दुकं तदर्चने मनुं विद्धि छन्दो गायत्रिकाश्च सदाशिवरुचिर्देवो दत्तात्रेयश्चतुर्भुजः मनुरेकाक्षरोस्यायं जाप्यो गर्भादितारणः रः कक्षर भूमिदत्तैकाक्षरयङ्मनुः षडक्षरो योगदोयं सर्वसम्पत्समृद्धीकृत् वृष्यादिः पूर्ववन्यासो बीजैः शाकावृतादिषु दत्तात्रेयम् शिवं शान्तमित्रनीलनिभं विभुम् आत्ममायारतं देवमवदूतं दिगम्बरम् भस्मोद्धूरितसर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहु मुदुराङ्गं प्रफुल्लकमलेक्षणम् ज्ञानयोगनिधिं विश्वगुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्वसाक्षिणं सिद्धसेवितम् इत्थोपनिषदं दत्तं ध्यात्वैकाग्र्यं मनुं जपेत स वाञ्छितं फलम् उक्त्वा परत्र श्रेय आप्नुयात् सैकाक्षरं चतुर्थ्यं तं दत्तात्रेयं तमोन्वितम् अष्टार्णमन्त्रं गायत्रम् विदिद्रां बीजमश्यतु चतुर्थीकीलकं शक्तिर्नमार्षः सदाशिवः दत्तात्रेयपदशार्थः सत्यानन्दचिदात्मकः बह्वीभावो नमोर्तस्तु पूर्णानन्दैकविग्रहः तारं सबिन्दुं तुण्डारणम् दुर्गां क्रों सूर्यमेहि च दत्तात्रयेति सम्बुध्य स्वाहान्तं द्वादशाक्षरम् सर्वकामदुःखम् विद्धि गायत्र्यम् भो शिवार्षकम् पराभयदहस्तम् यो भजेदाभ्याम् महाव्रतः सर्वान् कामानि हैवाप्त्वा

कृत्वा यजद्येवदेवं यन्त्रमभीष्टतं हरे कृष्ण उन्मत्तानन्ददायक दिगम्बरमुने बाल विशाचज्ञानसागर अनुष्टुभः शिवार्षोऽयं षड्भुजात्रेयदैवतः द्वाभ्यां द्वाभ्यां मृत्युरसोः शिवायमेकतो गले द्वाभ्यामेकैतेन दोदृक् द्वये द्वाभ्याम् ततास्त्रके विन्यस्य जपिता दोषमुक्तः सर्वोपकारकात् तारं वायुं क्लां कामं क्लम द्वां दुर्गाम् हूम् च विद्दिसौः दत्तात्रेयं चतुर्थ्यन्तं स्वाहान्तं षोडशाक्षरं वायुस्थाने तु वाक्बीचं नमां तेयो जयाथवा स्वाहैकत्र नमोऽन्यत्र शक्तिर्बीजं च कीलकम् तारच्चतुर्थी गायत्री मन्त्रराजः शिवोदितः हृदिद्वेके त्रीणि शिखायां चैकं कवचेदृशो चतुर्थीमन्त्रमस्त्रे च विन्यस्य चपकामदम् सच्चिदानन्दस्वरूपी मुक्तो भवत्ततः सिद्धगन्धर्वादिसङ्गी लक्षचाप्यष्टसिद्धिभाक् त्रिदेवलोकसञ्चारी कोटिचापी च दत्तवत् दशकोटिजपी साक्षाच्च रामरणवर्जितः द्विष्टकोटिजपे सिद्धः परकाय गतादिकृत् मन्त्रशक्तिरियं श्लोकापि गीता इहाप्यमी खड्गस्तम्भो जलस्तम्भो सेनासंवस्ततैव च इच्छासिद्धिर्वसिक्तम् च दिक्वालैः सहभाषणम् च चन्द्रवत् अग्निवत्सर्वभक्षत्वम् नित्यतृप्तत्वमेव च सर्वाभाषापरिज्ञानं सर्वचित्तावबोधनम् वा वाशीकूपसमुद्राणाम् पर्वतानां च चा चालनम् दत्तात्रेयमयः स्वच्छो भवेत्स इतिदं षोडशार्णस्य माहात्म्यं तत्प्रयत्ततह। प्राणो देयो मनुश्चक्षुश्चित्वा देयं शिरोवपुः न देयः षोडशार्णोऽसौ सचिष्याय माहात्मने महागुणवती देयः उप्येत प्रभुरन्यत मालाकमण्डलो वाद्यत्रिशूले शङ्खचक्रके वरदं दत्तात्रेयं त्रदीश्वरं ध्यात्वेत्थं विधि तन्मन्त्रचाप्युक्तपरभाग्भवेत् ॐ नमो भगवान् दत्तात्रेयस्मरणमात्रसन्तुष्टो महाभयनिवारणो महाज्ञानप्रदः चिदानन्दात्मा बालोन्मत्तपिशाचवेषो महायोग्यवधूतो न सूर्यानन्दवर्दनो त्रीपुत्रः ॐ भवबन्धविमोचनो ह्रीं सर्वभूतितः क्रों असात्याकर्षण ऐं वाक्प्रदः क्लीं जगत्त्रयवशीकरणः सौः सर्वमनः क्षोभणः श्रीं महासम्पत्प्रदो क्लौं भूमण्डलाधिपत्यप्रदः ्रां चिरञ्जीविष वशीपुरुपोषणाकर्षय ॐ विद्वेषय षडुच्चाटय ठः ठः स्तम्भय खें खें मारय नमः सम्पन्नय स्वाहा पोषय परमन्त्रपरयन्त्रपरतन्त्राणि सन्धिग्रहान्निवारय व्याधिन्विनाशय दुःखं हर दारिद्र्यं देहं पोषय चित्तं तोषय सर्वमन्त्रस्वरूपः सर्वतन्त्रस्वरूपः सर्वपल्लवस्वरूपः ॐ नमो महासिद्धः स्वाहान्तो मालामन्त्रः प्रथमान्तां क्रियाश्च व्याहरेत् विष्णुनोक्ता इमे मन्त्रा ब्रह्मणे कामधेनवः प्रयोगग्रहभूतारि पुत्रोगृक्तापभीतिहा कामिनोऽभीष्टपरदादेव सानित्यकारकाः तद्वच्च वज्रकवचं दत्तनामसहस्रकम् एषामन्यतमेनेशं यो वैदिकविधानतः उपास्ते चित्तशुद्ध्या समुच्यतेऽत्र परत्र वा दत्तात्रेयनिवासम् तथा चण्डालश्वगोकरं ब्रह्मादिस्तम्बपर्यन्तं समद्रुक्प्रणमेत् सुधीः चालकोभासकोस्तेषां सच्चिदात्मा स्वयं प्रभः अस्ति प्रियत्वेन भगवानेव नापरः यथाधिपे वशाभृत्य निर्माणा ईश्वरे तथा विदध्या स्वात्मनो दास्यं निरीहम् द्वैतदर्शने सङ्ख्योः सङ्ख्यं यथा लोके निरपेक्षं तथात्मनः परमात्मनापि सततं समादेः प्राक् प्रकल्पयेत् कर्तृत्वादीन मय्येके शुद्धे देहादिसाक्षिणि इति क्षणमसन्दिग्धं सर्वस्वात्मनिवेदनम् वरदेशादीन् दीपकः वेदधर्मगुरुं रुग्णं कष्टेन हि महामतिः श्रीदत्तलीराश्रवणं ययाचेतुष्ट एव सः गुरुः शिष्याय यत्प्राह सार उच्यते इति श्रीदत्तात्रयभक्तिनिरूपणस्तोत्रम्